केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मत्स्योदराय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तौ भगवशाचाः एते पंबालकाः एते शामविरोधेन ब्रह्मक्रमतमार्गे हेतु ओम भूः ओम भुवः ओम तवः ओम महः ओम जनः ओम तपः ओम सत्यम् ओम सदुरेण्यं भर्गो देवसुतिमहे धियो जनः प्रचोदयातो मापो ज्योतिरसमृतं ब्रह्म भूर्भुवस्सुरं श्रीभगवताग्नेय भगवद्गीते चतुर्दशे शोभने तृतीयमुहूर्ते श्रीमहाविष्णुराग्नेय प्रवर्तमानस्य अद्य ब्रह्मणः हृदयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानेन श्रीप्लवनाम संवत्सरे शुभपक्षे शुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषणविशिष्टायामस्यां शुभदितो यजमानस्य गोत्रस्नान्दस्य गौतमस्य गोत्रस्य गोपालाचरणं सत्यवतीनाम्यस्य यामिनीनाम्यस्य धामिनीनं सह कुटुम्बानां गौतमस्य गोत्रस्य मलिरामाचरणं लक्ष्मीनरसम्मानाम्यस्य सह कुटुम्बानां गौतमस्य गोत्रस्य ब्रह्मर्षि गोत्रस्य अमरदीपनाम्यस्य कल्याणनाम्यस्य अच्युतलक्ष्मणाम्यस्य ऋतिकानाम्यस्य सह कुटुम्बानां सनातन गोत्रस्य अशोकचार्यनाम्यस्य लक्ष्मीवायनाम्यस्य सन्तोषकुमाराम्यस्य नवज्योतिराम्यस्य कार्तिकेयनाम्यस्य भानुप्रियानाम्यस्य स्वाधीनं सह कुटुम्बानाम् उपनेरगोत्रस्य अशोक्यादनाम्यस्य रूपालीनाम्यस्य कौशिकनाम्यस्य तोरल्यादनाम्यस्य सह कुटुम्बानां सुपर्णस्य गोत्रस्य चन्द्रमूर्तिनाम्यस्य विचारीनाम्यस्य सह कुटुम्बानां बालकुलगोत्रस्य वेङ्कटरमणारेड्डिनाम्यस्य श्रीदेवीनाम्यस्य साईमनसनं साईमनजनं सह कुटुम्बानां शिरसारगोत्रस्य नारायणनाम्यस्य अन्नपूर्णनाम्यस्य जयङ्करं कृष्णसैनं सह कुटुम्बानां बालकुलगोत्रस्य कृष्णारेड्डिनाम्यस्य उमानाम्यस्य साईप्रीतं रेड्डनं सह कुटुम्बानां इरिकनोलगोत्रस्य शरच्चन्द्रारेड्डनं सुप्रियानाम्यस्य भगवान् रेड्डनाम्यस्य विवेकानं शोभानं सह कुटुम्बानां गोर्धनोलगोत्रस्य हर्षवर्धन रेड्डिनाम्यस्य मनीषं हर्षवर्धनं हिन्दुमतिनं सह कुटुम्बानां साङ्ख्यानगोत्रस्य श्रीशरणनाम्यस्य विजयलक्ष्मण श्रीकांतान सर्वेशनं बर्णिकरं श्रीनाथन प्रवर्तिनं सहस्रं सहस्रमानं कृष्णगोत्रस्य मुखे जयसिंहनाम्यस्य सोनीनाम्यस्य विकासनाम्यस्य अभिषेकनं सह कुटुम्बानां चरुकनोलगोत्रस्य महिपाल रेड्डनाम्यस्य मंजुळानाम्यस्य यशवंत रेड्डनं कवितानं सह कुटुम्बानां सौरसेनगोत्रस्य मनोचारिणाम्यस्य सुजातानाम्यस्य कृष्णानाम्यस्य बालजीवेङ्कटनं सह कुटुम्बानां दामर्यगोत्रस्य वेङ्कटरमणानाम्यस्य लक्ष्मीनं सह कुटुम्बानां अभवनस्य गोत्रस्य वंशीकृष्णानाम्यस्य हिमजानं सह कुटुम्बानां वैद्यमहाशिवगोत्रस्य विजयकुमारनाम्यस्य कल्याणनाम्यस्य विष्णुवनिकानाम्यस्य युवांशोदयानाम्यस्य सह कुटुम्बानां विपरीचन्द्रगोत्रस्य विकासनाम्यस्य पावनीनाम्यस्य लक्ष्मीश्रीनाम्यस्य वैभवनं सह कुटुम्बानां अक्षतलगोत्रस्य भानुशङ्कर नायडुनाम्यस्य अनितानायडुनाम्यस्य रवि आनन्दनायडुनाम्यस्य अनीजानायडुनाम्यस्य अनीजानायडुनाम्यस्य सह कुटुम्बानां निगुलपालगोत्रस्य मल्लेशनाम्यस्य नागमणिनाम्यस्य परमेश्वरनाम्यस्य साहित्यनाम्यस्य माधवनाम्यस्य सह कुटुम्बानां विप्पलगोत्रस्य नागवेङ्कटसन्दीपनाम्यस्य मोनिकानाम्यस्य ज्ञानजतीन्द्रानाम्यस्य वेङ्कटरानाम्यस्य श्यामलानाम्यस्य सह कुटुम्बानां
क्षणकुलगोत्रस्य नरेशनन्दस्य नागराणीनन्दस्य मनीश्वरं सात्विकनन्दस्य अन्विघ्नंस्य मनम्मनं सह कुटुम्बानां पैडिपालगोत्रस्य पापोरानन्दस्य शिवकुमारिनन्दस्य कृष्णकिरणन्दस्य विनयकार्तिकनन्दस्य दीप्तिमालिनन्दस्य केयानन्दस्य रोहितानन्दस्य सह कुटुम्बानां पशुपतिगोत्रस्य सत्यनारायणनन्दस्य चन्द्रकलानन्दस्य नवीनकुमारं चन्द्रितानन्दस्य हर्षं दक्षिण्यानन्दस्य सह कुटुम्बानां यालकुलगोत्रस्य मोहन देवीनन्दस्य वालिनन्दस्य ऋषिकेशनन्दस्य हरगुणं तिरुमलगोत्रस्य वेणुगोपाल रेड्डन्दस्य उमादेवनन्दस्य हर्षवर्धन रेड्डन्दस्य हरिवर्धन रेड्डन्दस्य हरकुटुम्बानां पद्मनाभगोत्रस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौर्यतेजानन्दस्य सुब्बारावनन्दस्य वेङ्कटरमणनन्दस्य हरकुटुम्बानां भारतगोत्रस्य वलिनानन्दस्य देशनन्दस्य वेङ्कटश्रीकान्तनन्दस्य हरकुटुम्बानां कौंडिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य अनितानन्दस्य दशेधरगौडनन्दस्य सतीशगुणश्चरितानन्दस्य आदित्यगौडनन्दस्य विनयकुमारगौडनन्दस्य अमन्तिकरन्दस्य हरकुटुम्बानां कौंडिन्यगोत्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसायगौडनन्दस्य श्राव्यानन्दस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य नागभूषणगौडनन्दस्य स्वरूपिणन्दस्य साईतेजगौडनन्दस्य संगीतानं सहकुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य शरणनन्दस्य वल्लभनन्दस्य सहकुटुम्बानां रामानुजगोत्रस्य सन्दीपनन्दस्य श्रावणनन्दस्य सहकुटुम्बानां बाष्पनब्रह्मर्षिगोत्रस्य नागराजुनन्दस्य श्रीलतानन्दस्य शिवकुमारनन्दस्य नागाङ्ख्यानन्दस्य सहकुटुम्बानां रविकुलगोत्रस्य चन्द्रमौलिनन्दस्य बकलादेवीनन्दस्य पृथ्वीनन्दस्य पुष्पानन्दस्य निर्वीणन्दस्य सहकुटुम्बानां नागस्य गोत्रस्य शान्तिस्वरूपपात्रनन्दस्य प्रवारिनन्दस्य सहकुटुम्बानां मिथुनकुलगोत्रस्य ईश्वररावणन्दस्य सत्यवतिनन्दस्य लोकेशनन्दनन्दस्य गुरुचरणनन्दस्य मिहिरानन्दस्य किशोरनन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निकितानन्दस्य गान्धीनन्दस्य नेतुनन्दस्य निधिश्रीनन्दस्य सहकुटुम्बानां मातृदेशगोत्रस्य सूर्यनारायणमूर्तिनन्दस्य करुणश्रीनन्दस्य सहकुटुम्बानां कौटिल्यगोत्रस्य कनकराजुनन्दस्य सीतानन्दस्य रत्नगिरन्दस्य दैलक्ष्यतानन्दस्य सहकुटुम्बानां पुरीनगोत्रस्य शिवशङ्कररेड्डन्दस्य दोषानन्दस्य इष्टनं रघुनन्दस्य सहकुटुम्बानां दिनकरगोत्रस्य पवनकुमारनन्दस्य पद्मावती हिरण्मयनन्दस्य आनन्दस्य सहकुटुम्बानां वसिष्ठमहाराजगोत्रस्य किरणकुमारनन्दस्य प्रियाङ्कानन्दस्य इप्सितानन्दस्य जयरामनन्दस्य सहकुटुम्बानां दक्षिणमहामेगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य बालतेजानन्दस्य महिलानन्दस्य गौतमनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतरामनन्दस्य सुभदानं संगीतानं चरितानन्दस्य सहकुटुम्बानां पार्थोरथगोत्रस्य साम्बशिवदीपट्टनन्दस्य शैलजानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवीनन्दस्य सहकुटुम्बानां वसिष्ठमहाराजगोत्रस्य साईदेशनन्दस्य स्नाननन्दस्य रिहानन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहनदावनन्दस्य रेणुकानन्दस्य साईदीक्षानन्दस्य प्रीतिनन्दस्य सहकुटुम्बानां छन्दकुलगोत्रस्य सन्तोषकुमारं नित्यानन्दस्य वेङ्कटरमणं सहकुटुम्बानां गौरवगोत्रस्य पट्टाभिरामाचरणनन्दस्य माधवीनन्दस्य सहकुटुम्बानां भार्गवगोत्रस्य रविचन्द्रनन्दस्य रामानीलानन्दस्य सहकुटुम्बानां आत्रेयगोत्रस्य एं ममतनन्दस्य लक्ष्मीदिव्यानन्दस्य लक्ष्मीलक्ष्मणन्दस्य सहकुटुम्बानां नेदूरगोत्रस्य रवीन्द्रनाथरेड्डन्दस्य सुभाषरेड्डन्दस्य निहारिकारेड्डन्दस्य कार्तिकरेड्डन्दस्य रामसुब्बारेड्डन्दस्य नागलक्ष्मणन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य अनुजराज्यस्य विजयानन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य प्रवीणकुमारनन्दस्य उमानन्दस्य ऋत्विकनन्दस्य मानसेनन्दस्य सहकुटुम्बानां जन्मेडगोत्रस्य सरोजिनीभाईनन्दस्य भाग्यानन्दस्य श्रीनिवासनन्दस्य प्रवीणकुमारनन्दस्य उमानन्दस्य ऋत्विकनन्दस्य मानसेनन्दस्य सहकुटुम्बानां मध्यमेडगोत्रस्य सरोजिनीभाईनन्दस्य भाग्यानन्दस्य कवितानन्द श्रीनिवासनन्द सिद्धार्थानन्द सहस्रानन्द सहकुटुम्बानां सोमराजगोत्रस्य इंदिराभाईनन्दस्य मोहन शिवकुमारनन्दस्य श्रुतिनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां पुलिगोत्रस्य राजेन्द्रनन्दस्य निर्मलनिदेशं रणीशं सहकुटुम्बानां पुरसारगोत्रस्य अभिषेकनन्दस्य नीलकण्ठस्य रियाशं सहकुटुम्बानां भारद्वाजगोत्रस्य ऋतुषानन्दस्य उमानन्दस्य विनायक
त्वं त्रैलोक्य कुटुम्बिनीं वंडीपूर त्वं त्रैलोक्य कुटुम्बिनीं बंधप्रजां धनलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती जयलक्ष्मी शांति मार्कण्डेयवत्रस्य श्रीकान्तनाम्यस्य महेश्वरनाम्यस्य कीर्तनमानुषन्तः ब्रह्माणं चौरण्डवत्रस्य विश्वनाथ प्रताप यादवनाम्यस्य सदनानाम्यस्य श्रेयाञ्जातनाम्यस्य नितीक्षयादनन्तः ब्रह्माणं सुब्रह्मण्यवत्रस्य अशोककुमारं शरदनाम्यस्य रीशं सिद्धानन्तः ब्रह्माणं पाण्डववत्रस्य बालकृष्णनाम्यस्य मधुरानाम्यस्य निरदानाम्यस्य तेजस्विनाम्यस्य मेधस्विनं देवांशं सह ब्रह्माणं वडकरशुभद्रस्य सत्यवतिदेवनन्दस्य परिकुमारं श्रीगौरणं च निष्कणं सज्जनन्दस्य पार्थनम्यसनं श्रीरामनं सह कुटुम्बानं दोकर्णभद्रस्य दयानन्द्यादनन्दस्य वरलक्ष्मीनन्दस्य वाणीशनन्दनन्दस्य नागराजवेदनं सह ब्रह्माणं कुलमालगोत्रस्य रोशनन्दस्य हिन्दुनन्दस्य अखिलनमिष्ठानं सह ब्रह्माणं कण्णकुलगोत्रस्य सैकृनन्दस्य प्रतिमानशिल्पकनन्दनं सह ब्रह्माणं पूजनभद्रस्य नरसिंहानन्दस्य विजयलक्ष्मणं चन्द्रशेखरं तदनं सह ब्रह्माणं पूजनभद्रस्य गीताश्रीनन्दस्य राजनं चन्द्रहासेनं सप्तदामिनं सह ब्रह्माणं भारद्वाजभद्रस्य रतनबालनन्दस्य सद्यारणीनन्दस्य ईश्वरनमर्षितनन्दस्य कार्तिकेयनन्दस्य सह ब्रह्माणं जगन्नाथभद्रस्य शङ्कररावनन्दस्य शोभाराणीनन्दस्य शिवकुमारनन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशनन्द्रियानं सह ब्रह्माणं कौण्डिन्यभद्रस्य जयरामगौडनन्दस्य राणीनन्दस्य रुक्कुमारं निखितानन्दस्य स्फुटनं सह ब्रह्म चन्द्रबालगोत्रस्य हरिप्रसादेन ज्योतिर्जितेन्द्रप्रसादेन गिरिप्रसादेन सह ब्रह्माणं परशुरामगोत्रस्य जयकुमारं रुद्रदेवनं सर्वज्ञम् अभियन्नं सह ब्रह्माणं कौण्डिन्यभद्रस्य वासवनन्दस्य काव्यानन्दस्य प्रणवेनं जयेश्वरं सह ब्रह्माणं मारुतगोत्रस्य हनुमन्तरानन्दस्य लक्ष्मीनन्दस्य पार्थानन्दस्य स्वातिनन्दस्य रघुनन्दनं सह ब्रह्माणं सनातनगोत्रस्य रघुचारिणन्दस्य लावण्यनन्दस्य दीपकनन्दस्य पवननन्दस्य चन्दोचरणं सह ब्रह्माणं सनातनगोत्रस्य लोकाश्रीनं सर्वनन्दस्य वेङ्कटानन्दस्य देवमानं सह ब्रह्माणं ब्रह्मनाथगोत्रस्य कोटेश्वर रावणस्य देशकुमारिणस्य वेङ्कटसायिनन्दस्य कृष्णनं सह ब्रह्माणं गर्गवत्रसंज्ञानं सर्वीनन्दस्य भास्करनं सह ब्रह्माणं पालकेयवत्रस्य सोमयनन्दस्य रूपदेवीनन्दस्य शरण्यनन्दस्य विद्येशनं सह ब्रह्माणं भगवत्रस्य सायिकिरणनन्दस्य देवलतानन्दस्य शरण्यनन्दस्य पद्मनं सह ब्रह्माणं भद्रपालगोत्रस्य सुधाकरणं सर्वजनन्दस्य भक्तिविषं हरिणं शरापेयनं समयकरणं सह ब्रह्माणं भद्रस्य वरुणकुमारेण दशमं धनचक्रानन्दस्य राजेश्वरनन्दस्य शिवधर्मनं सह ब्रह्माणं सनातनगोत्रस्य सिद्धार्थनन्दस्य प्रजश्रीनन्दस्य शोभानन्दस्य सह ब्रह्माणं मधुनन्दस्य रामगोपालनन्दस्य श्रावणस्य गोपालनन्दस्य विजयलक्ष्मणं सह ब्रह्माणं काङ्कटेयवत्रस्य वेणुगोपालनन्दस्य वाणीश्रीनन्दस्य वैनेत्रनन्दस्य प्रत्यक्षनं सह ब्रह्माणं
गोमनन्दस्य अच्युतरेण्डस्य आनन्दस्य संपूर्ण महालक्ष्मी महाकाली गोपालगोत्रस्य रविशङ्करनामस्य मामहेश्वरनस्य विजयलक्ष्मणस्य कुटुम्बानां प्रसादेन शिष्टगोत्रस्य विश्वनाथरवीन्द्रनस्य निर्मलनसचित्रस्य कुटुम्बानां बालगोत्रस्य मदनानिकरणस्य कुटुम्बानां कालीगोत्रस्य रमादेवीनां मनोदनं सूर्यरामस्य कुटुम्बानां कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लवशर्मा मीनाक्षी देवीनन्दस्य तेजस्वरणस्य टङ्कटगोत्रस्य संतोषरेड्डिनन्दस्य यशस्वीनन्दस्य मञ्जरेड्डिनन्दस्य विचित्रिनन्दस्य कुटुम्बानां कौण्डिन्यगोत्रस्य वासुदेवनन्दस्य साहित्यदिनन्दस्य दीपांशवर्णं दक्षिणं सावित्रिनन्दस्य कुटुम्बानां पुष्पं नमस्कारं చేసుకోండి ధ్యానం मुनपालगोत्रस्य वीरप्रवीणरेड्डी चैतन्यमानस्य निर्वाणन्दस्य कुटुम्बानां शिवगोत्रस्य संजयकुमारस्य चन्नानन्दस्य सूर्यकुमारस्य कार्तिकेयनन्दस्य कुटुम्बानां नागेन्द्रमाचोत्रस्य नंदितकुमारस्य समलेशनस्य देवकानन्दस्य देवकानन्दस्य रोहनन्दस्य गौतमकुमारस्य कुटुम्बानां गौतमगोत्रस्य हरिकुमारस्य सौजन्यनन्दस्य वेंकटनागरस्य कुटुम्बानां सौर्यकुलगोत्रस्य राजेन्द्रनन्दस्य विवेकानन्दस्य शिवरामकृष्णनन्दस्य बालाजीप्रसादं कलावतनस्य कुटुम्बानां धर्मगोत्रस्य वीरवेंकटसत्यनारायणवर्मनन्दस्य वाणीनन्दस्य सृजनवर्मनन्दस्य लक्ष्मीसृजनप्रियनन्दस्य ऋषिनन्दस्य कुटुम्बानां श्रीमात्रे नमः वज्रष्टवज्रस्य वेंकटसोमराजनन्दस्य शिल्पराजनन्दस्य सत्यनन्दस्य कुटुम्बानां दिवाकरगोत्रस्य जगन्मोहननन्दस्य भावनन्दस्य अयमानसनं भारतीनन्दस्य कुटुम्बानां राजनगोत्रस्य श्रीकल्याणनन्दस्य सदाराणीनन्दस्य श्रीवैष्णवनन्दस्य कुटुम्बानां रेणुलगोत्रस्य अश्विनरेड्डिनन्दस्य कामरेड्डिनन्दस्य टीनरेड्डिनन्दस्य प्रियांशरेड्डिनन्दस्य कुटुम्बानां चतुरगोत्रस्य राकेशनन्दस्य कुटुम्बानां कोणालगोत्रस्य दुर्गाप्रसादनन्दस्य सुब्बलक्ष्मणनन्दस्य यशवन्तवेंकटसाईकुमारनन्दस्य शान्तिकगौरप्रियानन्दस्य कुटुम्बानां समर्थनगोत्रस्य अग्निमित्रानन्दस्य सत्यनारायणस्य ज्ञानेश्वर रत्नमारणन्दस्य कुटुम्बानां परिगोत्रस्य अरुणकुमारनन्दस्य कवितानं गुणात्यानं गुणवर्धनन्दस्य कुटुम्बानां परिगोत्रस्य अनन्तकुमारनन्दस्य सत्यसोमनन्दस्य चन्द्रकलानन्दस्य कुटुम्बानां चिरकुलगोत्रस्य ओमरेड्डिनन्दस्य जितानन्दस्य श्रीरमणिनन्दस्य लक्ष्मणनन्दस्य राजारेड्डिनन्दस्य कुटुम्बानां कपटगोत्रस्य रङ्गगौडनन्दस्य मङ्गमानं साईरामनन्दस्य कुटुम्बानां चन्द्रगोत्रस्य वेङ्कटगुरुचरणकार्यनन्दस्य मधुरमानन्दस्य महालक्ष्मी साहित्यनन्दस्य श्रीनिवासरामनन्दस्य सत्यावतिनन्दस्य कुटुम्बानां कामरगोत्रस्य राधेनन्दस्य अंजम्मानन्दस्य कृष्णानन्दस्य गंगामणिनन्दस्य श्रीकान्तनन्दस्य मुरळीनन्दस्य योत्रानन्दस्य कुटुम्बानां पचिकामगोत्रस्य राधाकृष्णनन्दस्य भूतानन्दस्य दीपकनन्दस्य वैशालीनन्दस्य वेङ्कटरामनन्दस्य वीरानन्दस्य सहकुटुम्बानां पशुरेड्डिगोत्रस्य श्रीकान्तनन्दस्य ममतानन्दस्य श्रेयानन्दस्य मुकुन्दनन्दस्य अनुराधानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीनिवासराजनन्दस्य कृष्णकुमारीनन्दस्य ऋषिकेशानन्दस्य श्रीलक्ष्मीनन्दस्य अभिनन्दस्य अभिनन्दस्य सहकुटुम्बानां वेशनगोत्रस्य चन्द्रशेखररेड्डिनन्दस्य माधुरेनन्दस्य साईकृष्णरेड्डिनन्दस्य वज्रमानन्दस्य कुटुम्बानां भारतीयगोत्रस्य पुल्लयनन्दस्य हेमलतानन्दस्य सिद्धार्थसायित्रानन्दस्य भार्गवीनन्दस्य चारुहासनन्दस्य सुरतेजनन्दस्य कुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य रजितानन्दस्य हर्षवर्धनन्दस्य पटेलनन्दस्य चन्द्रगोत्रस्य कलाकरेड्डिनन्दस्य वालेश्वरनन्दस्य नागेश्वरनन्दस्य कुटुम्बानां कौण्डिन्यगोत्रस्य नरसिंहनन्दस्य लक्ष्मणनन्दस्य गीतानन्दस्य वेदनमारत्यनन्दस्य कुटुम्बानां पुलिगोत्रस्य प्रज्ञा वेङ्कटेश्वरनन्दस्य वेङ्कटरत्ननन्दस्य रमेशनन्दस्य कुटुम्बानां सनातनगोत्रस्य श्रीनिवासनन्दस्य पूर्णिमानन्दस्य रामनन्दस्य रमेशनन्दस्य कुटुम्बानां हरिचन्द्रगोत्रस्य वेङ्कटेश्वरनन्दस्य लक्ष्मीनन्दस्य वेङ्कटसाई चैतन्यानन्दस्य कुटुम्बानां बलगोत्रस्य विजयकुमारनन्दस्य नागराजसन्तोषकुमारनन्दस्य अनुषानन्दस्य श्रीरामनन्दस्य साईकिरणं राजेश्वरनन्दस्य कुटुम्बानां भट्टगोत्रस्य नागराजनन्दस्य कृष्णवेणन्दस्य वेङ्कटनन्दस्य केदानन्दस्य रघुरामानन्दस्य गिरिराजगोत्रस्य श्रीनिवासरावणचन्द्रलक्ष्मणस्य आदित्यकुमारसरदनन्दस्य कुटुम्बानां
कौण्डिन्यगोत्रस्य सुवीरनन्दस्य श्रीकरणधीरनन्दसञ्जनं सह कुटुम्बानां प्रेमशोत्रस्य विजयगोपालनन्दस्य लक्ष्मीगोपालनस्य चिन्नानन्दस्य राशसिद्धान्तनेत्रं तेजस्वरं सह कुटुम्बसतीशनन्दगोत्रस्य सतीशनसूर्यगोत्रस्य नागभूषणं ललितानन्दस्य वीरेन्द्रं चमार्षणम् आश्रित अनिष्णम् आद्यनमयानिष्णं सह कुटुम्बानां वेमगोत्रस्य कुमारबाबुनन्दस्य प्रशान्तिनन्दस्य विजयकुमारनन्दस्य वेङ्कटरामनन्दस्य आनन्दमानन्दः कुटुम्बसङ्गमगोत्रस्य मतशेखर मधुसूदननन्दस्य पद्मावतीनन्दस्य हरिप्रसादनन्दस्य मंजुलानन्दस्य गगनानन्दस्य चंद्रप्रकाश दुर्चुनी देवशानंद सहकुटुंबानां पैलिबालगोत्रस्य अमरेन्द्ररेड्डनन्दस्य लिंगारेड्डनन्दस्य वसुमन्दिनन्दस्य विजयभास्कररेड्डं सरिप्रियं धनीरेड्डं मन्विरेड्डं सहकुटुंबानां गिरिशेट्टगोत्रस्य किरणकुमारनन्दस्य माधवनन्दस्य चिन्मयायितरस्य लिंगमन्तुभद्रं सहकुटुंबानां भाग्यरगोत्रस्य लिंगमनन्दस्य लावण्यसञ्जनस्य मणिहासनं सहकुटुंबं चण्डेश्वरगोत्रस्य विवेकानन्दस्य लीलावतीनन्दस्य विक्रान्तनन्दस्य पद्मनाभमरसिनं मच्छिनं सहकुटुंबानां वैनन्दगोत्रस्य माधवेन सहकुटुंबानां कलाटगोत्रस्य शेखरनन्दरडं दीक्षानं सहकुटुंबानां कपिलमहर्षिगोत्रस्य राजेश्वरनन्दस्य पुष्पानन्दस्य अभिषेकनन्दस्य प्रियानन्दस्य सहकुटुंबानां मात्रेयगोत्रस्य लक्ष्मीकानंद सहकुटुंबानां भक्ष्मणिगोत्रस्य साईनाथानन्दस्य माधवानन्दं सहकुटुंबं कणाधिपत्र धर्मेन्द्रं शोभानं अशोकनं राधिकरं सहकुटुंबानां मार्कण्डेयगोत्रस्य नित्यस्य नृत्यकानं सहकुटुंबानां पैडिबालगोत्रस्य वरसायकृष्णानन्दस्य वेङ्कटानन्दस्य दुर्गालक्ष्मणनन्दस्य मणिकण्ठनन्दस्य नागलक्ष्मणं सहकुटुंबानां भारगोऋषिगोत्रस्य वंशीकृष्णनन्दस्य ललितानन्दं सहकुटुंबानां काशीपतिगोत्रस्य पट्टाभिरामनन्दस्य बालसरस्वतीनन्दस्य रविकुमाररम्यस्य लक्ष्मणमादित्यरामन् सहकुटुंबानां रेचर्लगोत्रस्य जलसेनस्य ललितानन्दस्य वरुणकुमाररम्यस्य वन्दनं सहकुटुंबानां अक्षत्रगोत्रस्य सुब्रह्मण्यनन्दस्य मल्लवीनन्दस्य रम्यश्रीनन्दस्य सहिचरणं सहकुटुंबानां गणागणगोत्रस्य श्रीनिवासनन्दस्य नित्यानन्दं सहकुटुंबं चण्डेश्वरगोत्रस्य अशोकनन्दस्य प्रेमलतानाम्यस्य रामनं राकेशं सहकुटुंबानां चामरानन्दस्य मलाकुमार दिवाकर मणितनं सहकुटुंबानां बसवेश्वरगोत्रस्य कृष्णयानन्दस्य बसवेश्वरगोत्रस्य रमेशकुमारं सवर्णं कार्तिकं सहकुटुंबानां धर्मधरगोत्रस्य कृष्णयानन्दस्य विमलानन्दस्य शिवानन्दं सहकुटुंबानां मात्रेयगोत्रस्य आदित्यानन्दस्य बिहारिकानं सहकुटुंबानां विजयगौडगोत्रस्य श्रीधररेड्डिनन्दस्य प्रसन्नलक्ष्मीनन्दस्य सन्तोषरेड्डिनन्दस्य जयेशरेड्डिनं सहकुटुंबानां सौरभगोत्रस्य महेन्द्रयादवनन्दस्य कुमाराणीनन्दस्य स्नेहानन्दस्य साईशरणनन्दस्य मनोजनन्दस्य मल्लिकार्जुननन्दस्य सहकुटुंबानां पद्मानन्दं सहकुटुंबानां कौशिकगोत्रस्य अलोककुमारं संगीतकुमारनन्दस्य कुमारं श्रीकान्तं सहकुटुंबानां देवस्यगोत्रस्य हृदयकुमारनन्दस्य उदयनन्दस्य महाजनं सतीनं सहकुटुंबानां जनाद्रगोत्रस्य बालयनन्दस्य जनाबाबुनन्दस्य आनन्दनन्दस्य सौजन्यनन्दस्य श्रीलक्ष्मीनन्दस्य नवदुर्गा श्रीलक्ष्मीनन्दस्य सहकुटुंबानां वेदरस्य गोत्रस्य रामकृष्ण श्रीलक्ष्मी अन्नपूर्णं सहकुटुंबानां श्रीमात्रे नमः जय बोलो भोजपल्ली गौतम माता की जय आर्यगौरव गोत्रस्य वेंकटस्वामीनन्दस्य पद्मावतीनन्दस्य नित्यश्रीनन्दस्य महादेव हर शंभो शंकरालवट्टि आदित्य संजंबरं लिंगपरं सहकुटुंबानां मनोजनगोत्रस्य रतनं राजेश्वरनं सहकुटुंबानां अक्षयनगोत्रस्य नरसिंहरामनन्दस्य स्वप्नानन्दस्य लक्ष्मीकान्तनन्दस्य हेमन्तराजस्य लक्ष्मीसायनन्दस्य शारदानन्दस्य सहकुटुंबानां ब्रह्मचक्रगोत्रस्य वेणुमाधवनन्दस्य मोहिनीचन्द्रनन्दस्य नित्यसायिनन्दस्य सहकुटुंबानां अनन्तरशिवगोत्रस्य श्रीनिवासनन्दस्य मन्दिरानन्दस्य सायकृष्णनन्दस्य सहकुटुंबानां काश्मीरशिवगोत्रस्य निखिलनन्दस्य सहकुटुंबानां पालगोत्रस्य महेन्द्ररेड्डिनन्दस्य नीलकण्ठस्य सहकुटुंबस्य रविनन्दस्य अधिकरणस्य लक्ष्मणं सहकुटुंबानां शिवगोत्रस्य शंकरराजस्य शेखरानन्दस्य ओंकारनाथ शिवानन्दं सहकुटुंबानां चक्रवर्तीगोत्रस्य रविनन्दस्य अधिकरणस्य वीरस्य लक्ष्मणं सहकुटुंबानां पालगोत्रस्य महेन्द्ररेड्डिनन्दस्य गीतानन्दस्य ऋषिकृष्णं सहकुटुंबानां वणिकलगोत्रस्य वेंकटनारायणनन्दस्य निशावित्रनन्दस्य यतिराज श्रीनिवासनन्दस्य मोहिनीनं सहकुटुंबानां बैडिपालगोत्रस्य कोटवीर वेंकटसत्यनारायणनन्दस्य श्रीलक्ष्मीनन्दस्य
साई दुर्गा प्रसन्नस्य वेंकटदेवानंद सहकुटुम्बानां नागेश्वर गोत्रस्य श्रीनिवासनन्दस्य स्वातिनन्दस्य शिवानन्दस्य हर्षिकानन्द सहकुटुम्बानां सत्यकर्मानुष्कोत्रस्य बाणं प्रकाशानन्दस्य नागरेखानन्दस्य योगांशनन्दस्य पाण्डवानन्दस्य आर्यमानन्द सहकुटुम्बानां नक्षत्रगोत्रस्य भिक्षपतिनन्दस्य कुमारनन्दस्य साईकुमारनन्दस्य स्वातिनन्दस्य सहकुटुम्बानां कार्तिकगोत्रस्य श्रीनिवासनन्दस्य वसन्तनन्दस्य गीतानन्दस्य सहकुटुम्बानां गणापरगोत्रस्य साईनन्दस्य लक्ष्मीनन्दस्य हेमन्तनन्दस्य नंद्रीनन्दस्य साईकीर्तनन्दस्य गीतानन्दस्य सहकुटुम्बानां गौरीनन्दस्य पार्श्वनन्दस्य वेंकटेशानन्दस्य मंजुरानन्दस्य लक्ष्मीप्रसन्नानन्दस्य सहकुटुम्बानां पशुपलगोत्रस्य सौम्यनन्दस्य नागचन्द्रनन्दस्य वीरनन्दस्य सहकुटुम्बानां कौलिनिगोत्रस्य वेंकटकृष्णपरिन्द्रनन्दस्य अंजनी विजयकुटुम्बकुमारनन्दस्य विष्णुदेवकार्तिकनन्दस्य सहकुटुम्बानां कौलिनिगोत्रस्य प्रदीपनन्दस्य मन्दावतनन्दस्य वासुदेवनन्दस्य बालमहेशनन्दस्य सहकुटुम्बानां श्री भगवताज्ञय भगवत्प्रियचरणद्वाय प्रातःसन्ध्यां देवी पठितदा पूजाञ्जलिर्स्य ओं ध्यानम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणमस्ते नमः ध्यायामि ध्यायामि आवाहयामि नवरत्नविद्युतसिंहासनार्थम् अक्षतान् समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे अक्षता वस्त्रैकमार्गं पुष्पाणि समर्पयामि त्रैमार्जनमः यज्ञोपवेदं यज्ञोपवेदं परमं पवित्रं प्रजापतेर्यस्सादं पुरस्तात् आयुष्मक्रियं कलिमन्तनुप्रं यज्ञोपवेदं परमं सचेतः यज्ञोपवेदार्थम् अक्षतानर्प्यं पुष्पाणिमर्पयामि त्रैमार्जनमः गन्धं गन्धद्वारा चंदनंदमर्पयामि आयने परायणे दुर्वारवन्तु पुष्पणे तदाष्टपुण्डरीकान् समुद्रस्य गृहायणे अलङ्करणार्थं पुष्पाणि समर्पयामि श्रीमान्नमः नानाविधपरिमलपत्रपुष्पपूजा समर्पयामि ॐ ॐ ॐ कृत्ये नमः विकृत्ये नमः विद्याय नमः शुद्धाय नमः शुभवत्ये नमः सत्ये नमः परमात्मिकाय नमः वाचे नमः पद्माय नमः पद्माक्षे नमः पद्मसुन्दरी नमः पद्मोद्भवाय नमः पद्मनाभप्रियाय नमः रमाय नमः पद्मबालाधराय नमः देव्ये नमः पद्मज्ञे नमः पद्मगन्धे नमः पुण्यगन्धाय नमः सुखसन्नाय नमः नारायण नमः शारदरत्ने नमः देवपत्रवर्णे नमः नवदुर्गाय नमः महाकाली नमः ब्रह्मविष्णुवासनाय नमः कालज्ञानपन्नाय नमः गणेश्वर्ये नमः शिवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः श्रीकृष्णाय नमः रावणाय नमः श्रीधराय नमः श्रीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अवरक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः श्रीन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः जातवेदः सनः परजुतनिर्धारस्मानावेवसुन्दरितात्मज्ञे कर्मफलेषु दुष्टान् दुर्गां देवी गुप्तरणमहं प्रपद्ये अतरसितरसे नमः अग्ने त्वं वारयानुज्यो अस्मान् स्वस्ति प्रति दुर्गाणि विश्वाः कोष्ठपृथिवी बहुलान उर्वे मम त्वकायनयाय संयोः विश्वायनो दुर्गः जातवेदस्यन्नं न आवादृतादिपरिषि अग्नेऽत्रिमं मनसा गुणारोस्माकं भूतविदाधनूनां प्रतनाय तकुत्सहमानं प्रभयेवं भवेम परमाद्दस्तादु सनः करुयदुर्गाणि नावेवसुन्दरिताज्ञे तरुणोषिकमीड्यो हरे जनाच्च होत नव्यश्चतत्सि स्वाञ्जाग्ने आत्मव्यञ्च सौभगमाय दृष्ट गोविरदृष्टमय्यो विसत्यन्तवेन्द्र विष्णु संचरेमनागस्य पृष्ठमहितं पदानो वैष्णवीं लोक यमालयन्तान् गात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ शान्तिः शान्तिः श्रीमाचरमा नानाविध परिमलपत्रपुष्पपूजां समर्पयामि
समर्पयामि साक्षात् दीपदर्शय नैवेद्यम् ओम भूर्भुवस्वः ओम समर्पयामि ताम्बूलार्थं मक्षदानं समर्पयामि कर्पूरनीराजनम् मंत्रपुष्पं राजाधिराजाय प्रथयताहिने नमो वजम्मये श्रवणाय कुर्महे समें कामकामाय मश्यं कामेश्वरो वै श्रवणोदराय वै श्रवणाय महाराजाय महान्तब्रह्मा ओं तद्वायुः ओं तदात्मा ओं तत्सत्यम् ओं तत्सर्वम् ओं तत्परो नमः सर्वभूतेषु गुहायां विश्वमोदशब्दं यज्ञस्तं षट्कारस्तं इन्द्रस्तं रुद्रस्तं विष्णुस्तं ब्रह्मस्तं तदारः भोज्यतिरसमृतं ब्रह्मभूर्भुवस्वं ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्मादिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवं वेदोक्तमुपर्ण नमस्कार सहस्रनमस्कारम् अपरनमस्कार पूजानर्पणीयं मन्त्रहेण क्रियाहेयं भक्तिहीनं परमेश्वरे समयानि देवानां षोडशोपचारपूजां समर्पयामि